पिबत वसा वसा पावानः पिबतान्तरिक्षस्य हविरसि स्वाहा दिशः प्रदिश आदिशो विदिश उदिशो दिव्यः स्वाहा पयोदधि घृतं चैव मधु च शर्करायुतां पंचामृतं मया नीतं स्नानार्थं प्रतिगृह्यतां पूर्ववा स्वाहा दूधेश्वर महादेवाय नमः कृतस्नानं समर्पयामि अथ मधुस्नानं ओम मधुवातारितायते मधुक्षरन्ते सिन्धवः माधवीर्नः सन्तोषदेहि मधुनग्धमुतोषो मधुमत्वार्धिवग्गोरजः मधुद्योरस्तु नः पिता मधुमानो वनस्पति मधुमाव अस्तु सूर्यः माधवीर्गावो भवन्तु नः पयोदधि घृतं चैव मधु च शर्करायुता